श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। हरिः ॐ। वनस्पतिरसोद्भूतो गन्धाढ्यो गन्ध उत्तमः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपमाघ्रापयामि। साज्यं च वर्ति संयुक्तं मणिना योजितं मया। दीपं गृहाण देवेश त्रैलोक्यतिमिरापह। दीपं दर्शयामि। धूपदीपानान्तरेण महानैवेद्यं निवेदयामि। ॐ अन्नपतेर्नस्य नो देहनमीवस्य शुष्मिणाः प्रप्रदातारन्तारिशौर्जन्नो धेहि द्विपदे चतुष्पदे। चतुष्कोणमण्डलं कृत्वा तदुपरि नैवेद्यपात्रं निधाय गायत्रीमन्त्रेण पात्रान् सम्प्रोक्ष धेनुमुदराम् अमृतीकृत्य सत्यन्तवर्तेन परिषिञ्चामि। नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। प्रार्थनापूर्वक नमस्कारं करोमि तथा च मङ्गलारार्तिक्य दीपं दर्शयामि।